नमस् नमस्त नमस्त नमो नमः या देवी सर्वभूतेषु दयारूपेण संचिता नमस् नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस् नमस् नमस्त नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्य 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्य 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 नमो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्येत्रम्बके गौरे नारायणे नमस्तुते नारायणे नमस्तुते नारायणे नमस्तुते सुखकर्ता सुखकर्ता भरता समा ना बोले भाते रक्षकटे ओनी हो भाते रक्षकटे ओनी पात चोड़े घंटे हार मुक्ता बड़ा घंटे के पद के कासे पे तामर पेवरा का से पेवरा य मने मावर्णाचिता चतुर्थे च दिवसे विश्वव्यापकजननी विश्वव्यापकजननी विश्व उपासकापासे अम्बेदं करणी पूर्णकृपे पासे जगत माते मनमोहिनी जगतमाते हो। जगत माते मनमो भक्तान पे माओले भक्त हारमुक्तापणा योगवा मागता प्रसन्नतालेव दिवसे अष्ट बोधा नारायणी अष्ट बोधा नारायणी सया ते पर्वते पाले उबे जगत चरणी हो मन है माझे मोहले चरण आलो तुझ लागुनी हो चरण आलो तुझ लागू we कित मार से रही हो राक्ष सा कित मार से रही होारामदासा आश्रद ശിവാണ വന്ദന ഡോണ തുണ ആനന്ദ तमेव माता पिता तमेव तमेव बन्धु सता तमेव तमेव विद्या वृढं तमेव तमेव सर्वं मम तेन देव कायेण वाचा मसेन्द्रिया न बुद्धात्मना मा प्रकृतिस्वभाव करोणि यत् तं सकलं परस्मे नारायणार्थे समर्पयाम् अचुतम् केशवं राम नारायणम् कृष्णं दामोदरं वासुदेवं वजे

यदेन यज्ञमैरन्त देवास्तानि धर्माणि प्रथमान्यासन्न हे हनाकम् महिमाणाम् सजन्तयत्र पाहिने नमो वै शवणाय कुर्महे शमे कामान् काम कामा वैयम् कामे शवणो वै श्रवणो ददातु भुभे राज वै शवणायाम् ओम स्वस्ति साम्राज्यम भोज्यम स्वराज्यम वैराज्य पारमेष्टम राज्यम महाराज्य माधिपत्यमय समंत पर्याते शात सार्वभौमात सार्वशान्धात काल परार्धात पृथ्वे समुद्र पर्यंताया मे करारिति तदप्रिय श्लोको यतो मर्त परवेष्टारो मर्त